श्रीरुद्रविभूतिस्तोत्रम्। नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मिदुष्टमाय सर्वाय शिपिविष्टाय रंहसे। नमस्ते कालकालाय नमस्ते रुद्रमन्यवे। नमः शिवाय रुद्राय शंकराय शिवाय ते। उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि न। नमः शिवाय सर्वाय शंकरायार्तिहारिणे। ग्रहाधिपत्ये भगवान् व्यसिञ्चद्दिवाकरम्। वृक्षाणाम् औषधीनां च सोमं ब्रह्मा प्रजापतिः। अपां च वरुणं देवं धनानां यक्षपुङ्गवम्। आदित्यानां तथा विष्णुं वसूनां पावकं तथा। प्रजापतीनां दक्षं च मरुतां शक्रमेव च। दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवम्। धर्मं पितॄणाम् अधिपं नैऋतिं पिशितासीनां। रुद्रं पशूनां भूतानां नन्दीनां गणनायकम्। वीराणां वीरभद्रं च पिशाचानां भयङ्करम्। मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां। रुद्राणां देवदेवेशं नीललोहितमीश्वरम्। विघ्नानां व्योमजं देवं गजास्यं तु विनायकम्। स्त्रीणां देवीं उमां देवीं वचसां च सरस्वतीं। विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा। हिमवन्तं गिरीणां तु नदीनां चैव चाह्नवीं। समुद्राणां च सर्वेषां धिपं पायसां निधिं। वृक्षाणां चैव शाश्वतं प्लक्षं च प्रपितामह। गन्धर्वविद्याधरकिन्नराणामीशं पुनश्चित्ररथं चकार। नागाधिपं वासुकिमुग्रवीर्यं शर्वाधिपं तक्षकमुग्रवीर्यम्। दिग्वारणानाधिपं चकार। गजेन्द्रमेरावतमुग्रवीर्यम्। सुपर्णमीशं पततामथाश्व राजानमुच्छे स्रवसं चकार। सिंहं मृगाणां वृषभं गावां च मृगाधिपानां सर्वं चकार। सेनाधिपानां गुहमप्रमेयम्। श्रुतिस्मृतीनां लकुलीशमीशम्। अभ्यसिञ्चित् सुधर्माणां तथा शङ्खापदं दिशां। केतुमन्तं क्रमेणैव हेमरोमाणमेव च। पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरम्। चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजम्। नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मिदुष्टमाय सर्वाय शिपिविष्टाय रंहसे। नमस्ते कालकालाय नमस्ते रुद्रमन्यवे। नमः शिवाय रुद्राय शंकराय शिवाय ते। उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि न। नमः शिवाय सर्वाय शंकरायार्तिहारिणे। ग्रहाधिपत्ये भगवान् व्यसिञ्चद्दिवाकरम्। वृक्षाणाम् औषधीनां च सोमं ब्रह्मा प्रजापतिः। अपां च वरुणं देवं धनानां यक्षपुङ्गवम्। आदित्यानां तथा विष्णुं वसूनां पावकं तथा।
प्रजापतीनां दक्षं च मरुतां सक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं धर्मं पितॄणाम् अधिपं नैऋतिं पिसितासीनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजं देवं गजास्यं तु विनायकं स्त्रीणां देवीम् उमां देवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव चाह्नवीं समुद्राणां च सर्वेषां धिपं पायसां निधिं वृक्षाणां चैव शाश्वतं लक्ष्यं च प्रपितामह गन्धर्वविद्याधर किन्नराणा मीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं शर्वाधिपं तक्षकमुग्रवीर्यं दिग्वारणानाधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानमुच्छे स्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां सर्वं चकार सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीसमीशम् अभ्यसिञ्चित् सुधर्माणां तथा शङ्खापदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजं नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मिदुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शङ्कराय शिवाय ते उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि न नमः शिवाय सर्वाय शङ्करायार्तिहारिणे ग्रहाधिपत्ये भगवान् व्यसिञ्चद्दिवाकरं वृक्षाणाम् औषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां सक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं धर्मं पितॄणाम् अधिपं नैऋतिं पिसितासीनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजं देवं गजास्यं तु विनायकं स्त्रीणां देवीम् उमां देवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव चाह्नवीं
समुद्राणां च सर्वेषां धिपं पायसां निधिं वृक्षाणां चैव चाश्वत्थं प्लक्ष्यं च प्रपितामह गन्धर्वविद्याधरकिन्नराणामीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं शर्वाधिपं तक्षकमुग्रवीर्यम् दिग्वारणानाधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानमुच्छे स्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां सरभं चकार सेनाधिपानां गुहमप्रमेयम् श्रुतिस्मृतीनां लकुलीसमीशम् अभ्यसिञ्चित् सुधर्माणां तथा शङ्खापदं दिशां हेतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजं नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मिदुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शङ्कराय शिवाय ते उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि न नमः शिवाय सर्वाय शङ्करायार्तिहारिणे ग्रहाधिपत्ये भगवान् व्यसिञ्चद्दिवाकरं वृक्षाणाम् औषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवम् धर्मं पितॄणाम् अधिपं नैऋतिं पिशितासीनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजं देवं गजास्यं तु विनायकं स्त्रीणां देवीं उमां देवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव चाह्नवीं समुद्राणां च सर्वेषां धिपं पायसां निधिं वृक्षाणां चैव चाश्वत्थं प्लक्ष्यं च प्रपितामह गन्धर्वविद्याधरकिन्नराणामीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं शर्वाधिपं तक्षकमुग्रवीर्यम् दिग्वारणानाधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानमुच्छे स्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां सरभं चकार
सेनाधिपानां गुहमप्रमेयम् श्रुतिस्मृतीनां लकुलीसमीशम् अभ्यसिञ्चित् सुधर्माणां तथा शङ्खापदं दिशां हेतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजं नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मिदुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शङ्कराय शिवाय ते उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि न नमः शिवाय सर्वाय शङ्करायार्तिहारिणे ग्रहाधिपत्ये भगवान् व्यसिञ्चद्दिवाकरम् वृक्षाणाम् औषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवम् धर्मं पितॄणाम् अधिपं नैऋतिं पिसितासीनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकम् वीराणां वीरभद्रं च पिशाचानां भयङ्करम् मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरम् विघ्नानां व्योमजं देवं गजास्यं तु विनायकम् स्त्रीणां देवीं उमां देवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव चाह्नवीं समुद्राणां च सर्वेषां धिपं पायसां निधिं वृक्षाणां चैव शाश्वतं लक्ष्यं च प्रपितामह गन्धर्वविद्याधर किन्नराणामीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं शर्वाधिपं तक्षकमुग्रवीर्यम् दिग्वारणानाधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानमुच्छे स्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां सर्वं चकार सेनाधिपानां गुहमप्रमेयम् श्रुतिस्मृतीनां लकुलीसमीशम् अभ्यसिञ्चित् सुधर्माणां तथा शङ्खापदं दिशां हेतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजं नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मिदुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शङ्कराय शिवाय ते उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि न
नमः शिवाय सर्वाय शङ्करायार्तिहारिणे ग्रहाधिपत्ये भगवान् व्यसिञ्चद्दिवाकरम् वृक्षाणाम् औषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवम् धर्मं पितॄणाम् अधिपं नैऋतिं पिसितासीनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजं देवं गजास्यं तु विनायकं स्त्रीणां देवीम् उमां देवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव चाह्नवीं समुद्राणां च सर्वेषां दीपं पायसां निधिं वृक्षाणां चैव चाश्वत्थं प्लक्षं च प्रपितामह गन्धर्वविद्याधरकिन्नराणामीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं शर्वाधिपं तक्षकमुग्रवीर्यं दिग्वारणानाधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानमुच्छे स्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां सर्वं चकार सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीसमीशम् अभ्यसिञ्चित् सुधर्माणां तथा शङ्खापदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजं नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मिदुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शङ्कराय शिवाय ते उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि न नमः शिवाय सर्वाय शङ्करायार्तिहारिणे ग्रहाधिपत्ये भगवान् व्यसिञ्चद्दिवाकरम् वृक्षाणाम् औषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवम् धर्मं पितॄणाम् अधिपं नैऋतिं पिसितासीनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां
रुद्राणां देवदेवेशं नीललोहितमीश्वरम् विघ्नानां व्योमजं देवं गजास्यं तु विनायकम् स्त्रीणां देवीम् उमां देवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव चाह्नवीं समुद्राणां च सर्वेषां दीपं पायसां निधिं वृक्षाणां चैव चाश्वत्थं प्लक्षं च प्रपितामह गन्धर्वविद्याधरकिन्नराणा मीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं शर्वाधिपं तक्षकमुग्रवीर्यं दिग्वारणानाधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानमुच्छे स्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां सर्वं चकार सेनाधिपानां गुहमप्रमेयम् श्रुतिस्मृतीनां लकुलीसमीशम् अभ्यसिञ्चित् सुधर्माणां तथा शङ्खापदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरम् चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजम् नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मिदुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शङ्कराय शिवाय ते उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि न नमः शिवाय सर्वाय शङ्करायार्तिहारिणे ग्रहाधिपत्ये भगवान् व्यसिञ्चद्दिवाकरम् वृक्षाणाम् औषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवम् धर्मं पितॄणाम् अधिपं नैऋतिं पिशितासीनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजं देवं गजास्यं तु विनायकम् स्त्रीणां देवीम् उमां देवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव चाह्नवीं समुद्राणां च सर्वेषां दीपं पायसां निधिं वृक्षाणां चैव चाश्वत्थं प्लक्षं च प्रपितामह गन्धर्वविद्याधरकिन्नराणा मीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं शर्वाधिपं तक्षकमुग्रवीर्यं
दिग्वारणानाधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानमुच्छे स्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां सर्वं चकार सेनाधिपानां गुहमप्रमेयम् श्रुतिस्मृतीनां लकुलीसमीशम् अभ्यसिञ्चित् सुधर्माणां तथा शङ्खापदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजम् नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मिदुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शङ्कराय शिवाय ते उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि न नमः शिवाय सर्वाय शङ्करायार्तिहारिणे ग्रहाधिपत्ये भगवान् व्यसिञ्चद्दिवाकरम् वृक्षाणाम् औषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवम् धर्मं पितॄणाम् अधिपं नैऋतिं पिशितासीनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकम् वीराणां वीरभद्रं च पिशाचानां भयङ्करम् मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरम् विघ्नानां व्योमजं देवं गजास्यं तु विनायकम् स्त्रीणां देवीम् उमां देवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव चाह्नवीं समुद्राणां च सर्वेषां धिपं पायसां निधिं वृक्षाणां चैव चाश्वत्थं प्लक्षं च प्रपितामह गन्धर्वविद्याधरकिन्नराणामीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं शर्वाधिपं तक्षकमुग्रवीर्यम् दिग्वारणानाधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानमुच्छे स्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां सर्वं चकार सेनाधिपानां गुहमप्रमेयम् श्रुतिस्मृतीनां लकुलीसमीशम् अभ्यसिञ्चित् सुधर्माणां तथा शङ्खापदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजम्
श्रीरुद्रविभूतिस्तोत्रम् श्रीशिवार्पणमस्तु। ॐ श्री शिवाय नमः।